श्री राधाकृष्ण सुप्रभातम्। सत्यं धर्ममपीह रक्षितुमहो भूभारनाशाय वै दैते स्थापित सर्वदैवतगणान् संरक्षितुं लीलया लीलामानुषविग्रहः समभवद्यो न वा हरिर्भूतले राधाकृष्णमहाप्रभुः स भगवान् रक्षां करोत्वन्वहं गोपीरूपधरान् महामुनिगणान् गोरूपदेवान् सदा रक्षायै समनुग्रहाय च मुदां कृष्णं वपुः प्रापयः सोऽयं सार्वजनीनवन्दविभवो विश्वैकरक्षाकरः राधाकृष्णमहाप्रभो सुरपते ते सुप्रभातं शुभं सौन्दर्यं किल मूर्तमेव सकलं लोकैकविस्मापकं चौर्यं यस्य च भक्तसङ्गविनुतं पापापहं प्रत्यहं मुष्णन् यद्य हि कृष्णाचौर्यसुखताः भक्तस्य दुःखानि वै राधावल्लभ रासकेलिरसिक श्रीसुप्रभातं शुभं वेदान्तप्रतिपाद्यमानविभवो वेदैकवेद्यप्रभुः वंशीवादनलोलुपः व्रजजनानन्दैकदुर्यो विभुः विख्यातो भुवनेषु बालवपुषा वीणामुनीन्द्रस्तुतः राधालोलरमापते यदुपते ते सुप्रभातं शुभं राधावल्लभरचिताखिलमनाः कन्दर्पदर्पापः लीलालोलुपलब्धभक्तिसुलभ श्रीदेवकीनन्दन लीलामानुषलोलकुन्तलमहालावण्यरत्नाकर राधामाधव रम्यकेलुकुतुकिं ते सुप्रभातं शुभं पूज्याष्टक्षरमन्त्रमन्त्रितनमो नारायणाख्यप्रभो श्रीमद्वाद शमन्त्रनित्यमहित श्रीवासुदेव प्रभो राम्पू वैश्च षडक्षरैः सुविदित श्रीवीररामप्रभो राधाकृष्णमहाप्रभो किल गुरो ते सुप्रभातं शुभं त्वं सान्दीपनि सद्गुरोर्हि वचसा सामुद्रमग्रं शिशुम् आनीयापि च सुद्गरो हि निकटे प्रत्यर्पय सत्वरं तेन त्वां गुरुराट् प्रपूजयदहो पुत्रस्य लाभात् स्वकात् बोधेव त्वमिचिन्त्य विक्रमगुणस्ते सुप्रभातं शुभं भुक्त्वा तत्पृथुकं कुचेलगृहिणी सम्प्रेषितं सादरं विद्याभ्याससहायकस्य च गृहं श्रीसमुद्रं व्यदाह आर्तत्राणपरायणः स भगवान् सर्वस्वदानोद्यतः राधाकृष्ण सुसुन्दरार्तिहरण श्रीसुप्रभातं शुभम् आदित्यादिनवग्रहाश्च तिथयः होरा च योगास्तथा नक्षत्राणि च वास्तवः प्रतिदिनं दिक्पालभूतानि वा राधाकृष्णनिविष्टचेतसममीनो पीडयन्ति ध्रुवं राधाकृष्णमहाप्रभो तव शुभं सुप्रातमेवाद्यैः देवं त्वां शरणं गतोऽस्मि सततं राधामनोल्लासक त्वं मातासि पिता तथैव सहजो बन्धुश्च पुत्री सुतः सर्वस्वं हि मम त्वमेव सततं श्रीगोपिका प्रेमभ्राक् प्राहास्मन् सकुटुम्बकान् तव पद्धत्वन्दैक सेवारथान् राधाकृष्णमहाप्रभो त्रिभुवनक्षेम करस्यासु वै श्रीसुप्रभातमिमं समाधितमना यो वा पठेदन्वहं सो नित्यं विजयी समाप्तसुदनः सत्पुत्रपौत्रैर्वृतः दीर्घायुश्च निरामयश्च निवसेत् श्रीकृष्णकारुण्यतः इति श्रीराधाकृष्णसुप्रभातम्।